इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी अद्य नवदिल्ल्यां प्रथम अखिल भारतीय जनपद विधि सेवा प्राधिकरणोपवेशनस्य उद्घाटन सत्रं संबोधयिष्यति। प्रधानमंत्री नरेन्द्र मोदी अद्य विद्युत मंत्रालयस्य प्रमुख पुनरुत्थान वितरण क्षेत्र योजनायाः शुभारंभं करिष्यति। केन्द्रीय गृहमंत्री अमित शाह अद्य चंडीगढ़े मादक द्रव्य पदार्थानां व्यापारं राष्ट्रिय सुरक्षां च आलक्ष्य राष्ट्रिय सम्मेलनं संबोधयिष्यति। अपि च क्रीडा वार्तासु भारतेन प्रथम विंशति प्रतिविंशति अन्ताराष्ट्रिय क्रिकेट प्रतिस्पर्धायां वेस्ट इंडीज दलं 68 धावनांकैः पराजितम्। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी अद्य प्रातः 10 नवदिल्ल्यां प्रथम अखिल भारतीय जनपद विधि सेवा प्राधिकरणोपवेशनस्य उद्घाटन सत्रं संबोधयिष्यति। अस्य उपवेशनस्य आयोजनं राष्ट्रिय विधि सेवा प्राधिकरण द्वारा क्रियते। देशे आहत्य 670+ जनपद विधि सेवा प्राधिकरणानि सन्ति। प्रधानमंत्री नरेन्द्र मोदी अद्य विद्युत मंत्रालयस्य प्रमुख पुनरुत्थान वितरण क्षेत्र योजनायाः शुभारंभं करिष्यति। श्रीमोदी मध्याह्ने 12:30 उज्ज्वल भारतम् उज्ज्वल भविष्यः इति दृश्य श्रव्यान्तर्जालीयस्य समापनावसरे आयोजिते महोत्सवे भागं स्वीकरिष्यति। अयं कार्यक्रमः अस्य मासस्य 25 दिवसात् अद्य पर्यन्तं प्रचाल्यमाने स्वतन्त्रतायाः अमृत महोत्सवस्य भागरूपेण विद्युत क्षेत्रे विगताष्ट वर्षेषु विहित परिवर्तनानि प्रदर्शयितुं पावर एट 2047 इत्यनेन माध्यमेन विधीयते। अस्योद्देश्यं प्रशासनस्य विभिन्न विद्युत सम्बद्धोपक्रमेषु योजनासु कार्यक्रमेषु च जागरूकता उत्पादनम् अस्ति। कार्यक्रमावधौ प्रधानमंत्री 2,500,000,00,000 रूप्यकाधिकानां राष्ट्रिय ताप विद्युत निगम इत्यस्य विभिन्न परियोजनानां लोकार्पणं शिलान्यासं च करिष्यति। केन्द्रीय गृहमंत्री अमित शाह अद्य चंडीगढ़े मादक द्रव्य पदार्थानां व्यापारं राष्ट्रिय सुरक्षां च आलक्ष्य राष्ट्रिय सम्मेलनं संबोधयिष्यति। अस्मिन् सम्मेलने हरियाणा हिमाचल प्रदेश पंजाब चेति राज्याणां मुख्यमंत्रिणः चंडीगढ़स्य प्रशासकः सीम सुरक्षा बलस्य अधिकारिणः राष्ट्रियान्वेषण संस्थानम् इत्येतानि समेत्य अन्ये प्रमुखाः अपि भागं भजिष्यन्ति। इदं प्रथमं राष्ट्रिय सम्मेलनम् अस्ति यत्र केन्द्रीय गृहमंत्री विभिन्न राज्याणां मुख्यमंत्रिणः विभिन्न मादक पदार्थ प्रवर्तन संस्थाः उपस्थिताः भविष्यन्ति। गृहमंत्री अमित शाह नूतन राष्ट्रिय शिक्षा नीतेः द्विवर्षपूर्तिमालक्ष्य ह्यः नवदेहल्यां शिक्षा क्षेत्र सम्बद्धानां उपक्रमाणां शुभारम्भम् अकरोत्। अवसरे अस्मिन् शिक्षा कौशल विकास उद्यमिता मंत्री धर्मेन्द्र प्रधानः अपि उपस्थितः आसीत्। विधीयमानोपक्रमेषु डिजिटल शिक्षा, नवाचारः, शिक्षा कौशलयोर्मध्ये समन्वयः, शिक्षक प्रशिक्षणम् मूल्यांकनम् इत्यादयः सर्वे पक्षाः चर्चिताः। विचार विमर्शे राष्ट्रिय शिक्षा नीतिः 2020 इत्येतस्याः इदानीं पर्यन्तं प्रवर्तनमभिलक्ष्य चर्चाः जाता। अपि च क्रीडा वार्तासु भारतं त्रिनिदाद इत्यत्र ब्रायन लारा क्रिकेट अकादम्यां प्रथम विंशति प्रतिविंशति अन्ताराष्ट्रिय क्रिकेट प्रतिस्पर्धायां वेस्ट इंडीज दलं 68 धावनांकै पराजित्य 5 अस्यां श्रृंखलायां 0-1 अग्रत्वं भजते इति वार्ताः।